नान्तो न चारदीनत संप्रतिष्ठा अवकः यदगत्पार हरि बोला हरि हरि बोला हरि हरि बोला मैवांशो जीवलोके जीवभूतः सनातनः मनषष्ठानि नवाप्नोति दच्वा प्रज्वात्मति स्मरः बृहद्वैतानि संजाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तस्थितं वापि भुञ्जानं वानुनान्वितो विमोहानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः गन्तो योगिनश्चैन पश्यन्तात्मानवस्थितौ चक्नो प्राकृतत्मानो नन्यपश्यन्ति चेतसः यदादित्वं तेजो जगद्भासयतेऽखिलम् गच्छन् रामसि गच्छाग्नो तत्तेजो